इयं आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका निधिः तिवारी। आदौ मुख्य वार्ताः। राज्यसभायां प्रधानमंत्री राष्ट्रपतेः अभिभाषणस्य धन्यवाद प्रस्तावोपरि स्वकीयं संबोधनं संबोधितवान्। भारतीय जनता पार्टी इति दलं गोवा विधानसभा निर्वाचनाय अद्य स्वकीयं घोषणापत्रं लोक कल्याण संकल्प पत्र इति प्रख्यापितवान्। प्रधानमंत्री भाजपा दलस्य च वरिष्ठ नेता नरेन्द्र मोदी अद्य उत्तर प्रदेशे पंजाबे उत्तराखण्डे च आभासीय माध्यमेन जनसभाः संबोधयिष्यति। देशे राष्ट्रव्यापी सूच्यौषधाभियानस्य अन्तर्गतं साम्प्रतं यावत् 21,00,070 एकाब्जमितानि कोरोना प्रतिरोधी सूच्यौषधानि वितरितानि सन्ति। तत्रैव स्वस्थता मितिश्च 4.96% संजाता। अपि च गुजराते अहमदाबादस्य विशेष न्यायालयेन 2008 वर्षे अहमदाबादे विस्फोट प्रकरणे 49 अभियुक्ताः दोषित्वेन प्रवर्तिताः। प्रियाः श्रोतारः, कोरोना महामारी संकटं इदानीमपि पूर्णतो न दूरीभूतम्। अतः भवन्तः प्रार्थ्यन्ते यत् कोविड सूच्यौषधम् अवश्यमेव स्वीकुर्वन्तु, अनवधानतां नैव आचरन्तु, सहैव सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु, मुखनासिकावरकं धारयन्तु, दैहिकदूरतां पालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु, यतोहि औषधमपि समवधानतापि। अथ वार्ताः विशदीकृत्य। प्रधानमंत्री नरेन्द्र मोदी अद्य प्रोक्तवान् यत् देशः पात्रजनानां 100% सूच्यौषधीकरण दिशि अग्रेसरत्वं भजते। राज्यसभायां राष्ट्रपतेः अभिभाषणस्य धन्यवाद प्रस्तावोपरि सम्बोधयन् श्रीमोदी प्रोक्तवान् यत् कोविड महामार्याः जनमानस सम्मुखे समाह्वानं प्रकटितम्। असौ सम्बोधितवान् यत् 30,00,000+ भारतीयानाम् इच्छाशक्त्यैव अशेषे हि विश्वे भारतीय प्रयासाः प्रशंसिताः। प्रधानमन्त्रिणा नरेन्द्र मोदिना कोविड महामार्या प्रभावित्वेन सम्मुखीकरणाय स्वास्थ्यकर्मिणः, अग्रिमपंक्तिस्थाः कार्यकर्तारः, वैज्ञानिकाश्च प्रशंसिताः। श्रीमोदी प्रोक्तवान् यत् राष्ट्रपतेः अभिभाषणे समाजस्य विभिन्न वर्गाणां कल्याणाय सर्वकारीय प्रयासाः समाहिताः सन्ति। प्रधानमंत्री नरेन्द्र मोदी कांग्रेस दलं विभाजक नीतीनां समर्थनाय कट्वालोचितम्। प्रधानमंत्री कांग्रेस दलाय विभाजन परक सशासनस्य आरोपान् प्रकटयन् प्रोक्तवान् यत् देशस्य बृहत्तमं प्राचीनं च दलमेतत् विभाजक समूहस्य प्रमुखत्वेन ज्ञायते। लोकसभायां राष्ट्रपतेः अभिभाषणे धन्यवाद प्रस्तावोपरि स्वीयान् विचारान् प्रकटयन् प्रधानमन्त्री प्रोक्तवान् यत् विपक्षिदलैः मुम्बय्यां कोविड महामारी समये कर्मकराः स्वराज्येभ्यः पुनः स्वराज्येषु प्रेषिताः, येन महामारी सर्वत्र वर्धिता। असौ देहल्यामपि समस्थितिः प्रख्यापिता। प्रधानमन्त्री प्रोक्तवान् यत् भारते कीर्तिमत् संख्यायां प्रत्यक्षत्वेन वैदेशिक निवेशः वरिवर्धितः। अद्य भारतं नवीकरणीय ऊर्जा उत्पादने 5 देशेषु स्थानं भजते। भारतीय जनता पार्टी इति दलं गोवा विधानसभा निर्वाचनाय अद्य स्वकीयं घोषणापत्रं लोक कल्याण संकल्प पत्रम् इति प्रख्यापितवान्। भाजपा दलस्य वरिष्ठ नेता केन्द्रीय मंत्री च नितिन गडकरी पणजी क्षेत्रे घोषणापत्रम् उद्घाटितवान्। अवसरेस्मिन् भाजपा गोवा निर्वाचन प्रभारी देवेन्द्र फडणवीसः, मुख्यमंत्री प्रमोद सांवतः, भाजपा प्रदेश अध्यक्षः सदानंद शेतटतनवडेम समेत्य अनेके नेतारः उपस्थिताः आसन्। गोवा विधानसभा निर्वाचनाय एकस्मिन्नेव चरणे फरवरी मासस्य 14 मतदानानि भविष्यन्ति। श्री गडकरी प्रोक्तवान् यत् प्रधानमंत्री नरेन्द्र मोदी उत्तरी गोवायाः मापुसु क्षेत्रे फरवरी मासस्य 10 एकां जनसभां सम्बोधयिष्यति।
प्रियाः श्रोतारः, संस्कृत वार्तायाः संस्करणमिदं इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयं आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अपि च न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। प्रधानमंत्री भाजपा दलस्य च वरिष्ठ नेता नरेन्द्र मोदी अद्य उत्तर प्रदेशे, पंजाबे, उत्तराखण्डे च आभासीय माध्यमेन जनसभाः सम्बोधयिष्यति। भारतीय जनता पार्टी इत्यस्य दलस्य वरिष्ठ नेता प्रधानमंत्री च अद्य सायं 5 वादने जनचौपाल इत्यस्मिन् कार्यक्रमे उत्तर प्रदेशस्य रामपुरस्य, बदायूं क्षेत्रस्य, संभल क्षेत्रस्य च मतदातृन् आभासीय माध्यमेन सम्बोधयिष्यति। अवधेयास्पदं वर्तते यत् श्रीमोदी अद्य 2 वादने उत्तराखण्डे ऊधमसिंहनगरस्य नैनीतालस्य तथा 3:30 वादने पंजाबस्य फिरोजपुरस्य लुधियानायाः च मतदातृन् अपि दृश्य श्रव्य तंत्र माध्यमेन सम्बोधितवान्। तत्रैव उत्तर प्रदेशे विधानसभा निर्वाचनस्य प्रथम चरणस्य मतदान प्रचारस्य अद्य समापनम् अभवत्। अस्मिन् चरणे 58 आसनेभ्यः 10 फरवरी दिनांके मतदानानि भविष्यन्ति। भाजपा दलस्य अध्यक्षः जगत प्रकाश नड्डा अद्य गोवायां मुरिदा फातोर्दा नावेलीमयोः उभयोः क्षेत्रयोः जनसभाः सम्बोधयिष्यति। देशे कोरोना सूच्यौषधाभियानं द्रुतगत्या प्रवर्तमानम् अस्ति। देशे राष्ट्रव्यापी सूच्यौषधाभियानान्तर्गतं साम्प्रतं यावत् 120,70,000+ कोरोना प्रतिरोधि सूच्यौषधानि वितरितानि सन्ति। केन्द्रीय स्वास्थ्य मन्त्रालयेन विज्ञापितं यत् विगतासु 24 होरासु देशे 78,55,00,000 जनेभ्यः सूच्यौषधानि वितरितानि सन्ति। स्वस्थतामितिश्च 64.96% संजाता। विगते अहोरात्रे देशे भूयोपि 80,00,001,00,000 जनाः स्वस्थाः जाताः। अत्रांतरे समाने एव काले देशे 67,00,000+ संक्रमणस्य नवानि प्रकरणानि पुष्टिंगतानि। साम्प्रतं देशे 23,00,022,00,000 रोगिणः उपचर्यमाणाः सन्ति। गुजराते अहमदाबादस्य विशेष न्यायालयेन 68,00,000+ वर्षे अहमदाबादे विस्फोट प्रकरणे 49 अभियुक्ताः दोषित्वेन प्रवर्तिताः। एतेषु विस्फोटेषु 50 जनाः मृताः, नैके च व्रणिताः आसन्। मणिपुर विधानसभा निर्वाचनस्य प्रथम चरणाय अद्य नामांकनस्य अन्तिमः दिवसः। अस्मिन् चरणे 38 विधानसभा क्षेत्रेभ्यः फरवरी मासस्य 27 दिनांके मतदानानि भविष्यन्ति। द्वितीये चरणे च 22 विधानसभा आसनेभ्यः मार्च मासस्य 3 दिनांके मतदानानि भविष्यन्ति। मालदीवेन भारतीय व्यापारिभ्यः अनुमति पत्रकं विना प्रवेशस्य समुद्घोषणा कृता। मालदीवस्य विदेश मन्त्रालयेन विज्ञापितं यत् एषः निर्णयः अस्य मासस्य प्रथम दिनांकात् प्रवर्तयिष्यते। व्यापारिक उद्देश्यैः सह मालदीवं प्रति भारतीय यात्रिभ्यः 90-दिनात्मक अवधये प्रवेश प्रक्रिया समारब्धा। भारत मालदीवयोः मध्ये अनुमति पत्रकं विना प्रवेश सुविधा विषये संधौ हस्ताक्षराणि अभवन्, यत् अन्तर्गतं निर्णय एषः गृहीतः। अन्ते च मुख्यवार्ताः पुनरेकवारम्। राज्यसभायां राष्ट्रपतेः अभिभाषणस्य धन्यवाद प्रस्तावोपरि प्रधानमंत्री स्वकीयं संबोधनं संबोधितवान्। भारतीय जनता पार्टीति दलं गोवा विधानसभा निर्वाचनाय अद्य स्वकीयं घोषणापत्रं लोककल्याण संकल्पपत्रम् इति प्रख्यापितवान्। प्रधानमंत्री भाजपा दलस्य च वरिष्ठ नेता नरेन्द्र मोदी अद्य उत्तर प्रदेशे, पंजाबे, उत्तराखण्डे च आभासीय माध्यमेन जनसभाः सम्बोधयिष्यति। इति वार्ताः।